गेटिंग टु नो कम्प्यूटर्स् इति पाठार्थं भवद्भ्यः स्वागतम्। अस्मिन् पाठे वयम् सङ्गणकस्य विविधघटकानां विषये ज्ञास्यामः। वयं विविधघटकानां परस्परसंयोजनम् अपि ज्ञास्यामः। सामान्यतः सङ्गणकेषु विधद्वयमस्ति, डेस्कटॉप अथवा पर्सनल कम्प्यूटर तथा च लैपटॉप। अद्यत्वे टैब्स इति आख्यातानि टैब्लेट पीसी अपि प्रसिद्धानि सन्ति। सङ्गणकस्य कार्याणि। सङ्गणकं स्वाकारनिरपेक्षतया पञ्च मुख्यकार्याणि करोति। तत् दत्तांशान् निर्देशान् वा निवेशद्वारा स्वीकरोति। दत्तांशान् उपयोक्तुः आनुकूल्यानुसारं परिष्करोति। दत्तांशान् सङ्गृह्णाति, फलितरूपेण फलितांशं ददाति। सङ्गणकस्य अन्तःस्थानि सर्वाणि कार्याणि नियन्त्रयति। सङ्गणकस्य मूलभूतघटकाः अस्मिन् लैब परिलेखे यथा दर्शितं तद्वत् वर्तते। इन्पुट यूनिट, सेंट्रल प्रोसेसिंग यूनिट अपि च आउटपुट यूनिट। निवेशघटकः दत्तांशान् संविधिः च सङ्गणके व्यवस्थितरूपेण निवेष्टुं साहाय्यमाचरति। कीलफलकं, माउस, कैमरा, स्कैनर इत्यादीनि कतिचन निवेशसाधनानि सन्ति। प्रधानसंसाधनाङ्गम् अङ्कगणितीयान् अंशान् लॉजिकल क्रियाः च निर्वहति अपि च दत्तांशान् निर्देशान् च सङ्गृह्णाति। सामान्यतया प्रधानसंसाधनाङ्गम् अथवा सीपीयू एवं दृश्यते। घटकस्य अग्रतः पृष्ठतः च अनेके पोर्ट्स् सन्ति। शीघ्रमेव वयं तेषां विषये ज्ञास्यामः। एतानि दत्तांशान् निर्देशान् च स्वीकृत्य तानि परिष्कृत्य फलितं च ददाति। एतानि कार्याचरणानि एव संसाधनमिति कथ्यते। अनन्तरं फलितं दत्तांशैः निर्देशैः च सह सङ्ग्रहघटके सङ्गृहीतं भवति। फलितघटकः दत्तांशतः फलितानि उत्पादयति। मॉनिटर अपि च प्रिंटर इत्येतानि कतिचन फलितसाधनानि सन्ति। सामान्यतया डेस्कटॉप सङ्गणके चत्वारः मुख्यघटकाः भवन्ति। ते मॉनिटर, सीपीयू, कीबोर्ड अपि च माउस। कैमरा, प्रिंटर अथवा स्कैनर एतानि अपि सङ्गणकाय संयुक्तुं शक्यानि। एतत् मॉनिटर अथवा सङ्गणकपटलं वर्तते। एतत् दूरदर्शकपटलमिव दृश्यते। एतत् सङ्गणकस्य विजुअल डिस्प्ले यूनिट अस्ति। एतत् सङ्गणकस्य यूजर इंटरफेस दर्शयति। वयं कीलफलकम् अपि च माउस इत्येतौ उपयुज्य विविधानि प्रोग्राम्स् उद्घाटयितुं शक्नुमः। अपि च सङ्गणकेन सह परस्परव्यवहारमपि कर्तुं शक्नुमः। लेखाः, अक्षराणि इत्येतादृशान् अन्यान् अपि आदेशान् सङ्गणके निवेष्टुं कीलफलकस्य आरचना कृता वर्तते। एतत् सङ्गणकस्य माउस वर्तते। सामान्यतया अस्मिन् नोत्तुं योग्ये द्वे कीले तयोर्मध्ये किञ्चन स्क्रोल पिञ्जः अपि वर्तते। माउस इत्यस्य वामकीलस्य नोदनेन अधिकतया सर्वाः अपि क्रियाः क्रियान्विताः भवन्ति। तस्य दक्षिणकीलनोदनेन शॉर्टकट इत्येतादृशाः सामान्याः क्रियाः सक्रियाः भवन्ति। स्क्रोल पिञ्जस्य सारणेन उपरि अधः सारयितुं माउस चक्रस्य उपयोगः भवति। कीलफलकमतिरिच्य सङ्गणकेन सह व्यवहर्तुं माउस इत्येतत् किञ्चन अपरं साधनं वर्तते। अधुना सीपीयू इत्यस्य विविधभागान् पश्यामः। अत्र सीपीयू इत्यस्य अग्रतः किञ्चन मुख्यपिञ्जः वर्तते। सः पावर ओन् पिञ्जः वर्तते। सङ्गणकं चालयितुं अस्य पिञ्जस्य नोदनम् अत्यावश्यकं वर्तते। अत्र किञ्चन रीसेट् इति पिञ्जः अस्ति। आवश्यकतायां सत्यां सङ्गणकस्य पुनश्चालनाय पिञ्जोऽयं सहकरोति। एवमेव अग्रतः द्वयम् अथवा अतोऽप्यधिकं USB पोर्ट्स् द्रष्टुं शक्नुमः। एतेन समं किञ्चन DVD, CD-ROM, रीडर राइटर अपि द्रष्टुं शक्नुमः। स्मृतिशलाकाः सङ्गणकाय योजयितुं USB पोर्ट् उपयुज्यते। अपि च CD अथवा DVD इत्यस्य पठनार्थम् अथवा तस्मिन् मुद्रापयितुं DVD, CD-ROM रीडर राइटर इत्यस्य उपयोगः भवति। अधुना वयं सङ्गणकस्य पृष्ठतः पश्यामः। CPU इत्येतत् सङ्गणकस्य इतरसाधनैः सह योजयितुं पृष्ठतः विद्यमानानि पोर्ट्स् उपयुज्यते। केबल इत्यस्य साहाय्येन कार्यमिदं भवति। CPU इत्यस्य अन्तः अनेके घटकाः सन्ति।
सङ्गणकं यदा सक्रियमस्ति तदा एते सर्वे अपि घटकाः कार्यं कुर्वन्ति अपि च उष्णम् उत्पादयन्ति पृष्ठतः विद्यमानानि व्यञ्जनानि घटकान् शीतलीकर्तुं वायुसञ्चारं कल्पयति नो चेत् अत्युष्णेन CPU इत्येतत् नष्टं भविष्यति एतेन दत्तांशानाम् अपि नाशः भविष्यति एतत् केस् कूलिंग फैन् अस्ति एतत् CPU इत्यस्य तापमानं सामान्यस्थितौ स्थापयति एतेन अत्युष्णता निवारिता भवति PSU इति कथ्यमानं पवर् सप्लाई युनिट् सङ्गणकाय विद्युच्छक्तिं प्रवाहयति अधुना CPU इत्यनेन सह कथं विविधघटकाः योक्तव्याः इति ज्ञास्यामः अत्र यथा दर्शितं सर्वान् अपि घटकान् उत्पीठिकायाः उपरि स्थापयामः अथ च सर्वाणि अपि केबल्स् उत्पीठिकायाः उपरि स्थापयामः प्रथमतया वयं मोनिटर इत्येतत् CPU इत्यनेन समं योजयामः यथा अत्र दर्शितं पवर् केबल इत्येतत् मोनिटर इत्यनेन समं योजयन्तु अधुना अपरध्रुवं पवर् सप्लाई सॉकेट इत्यनेन समं योजयन्तु एतत् CPU इत्यस्य पवर् केबल वर्तते अत्र यथा दर्शितं एतत् CPU इत्यनेन समं योजयन्तु अनन्तरं एतत् पवर् सप्लाई सॉकेट इत्यनेन समं योजयन्तु अनन्तरं यथा अत्र दर्शितं कीलफलकस्य केबल इत्येतत् CPU कृते योजयन्तु कीलफलकाय यत् पोर्ट् अस्ति तत् सामान्यतया पर्पल वर्णेन भवति माउस इत्येतत् हरितवर्णस्य पोर्ट् इत्यनेन योक्तुं शक्नुमः पर्यायरूपेण USB कीलकस्य माउस इत्यस्य च योजनं कस्मिन् अपि USB पोर्ट् मध्ये कर्तुं शक्नुवन्ति अवशिष्टानि USB पोर्ट् इत्येतानि स्मृतिशलाकां हार्ड डिस्क इत्यादीनां योजनाय उपयोक्तुं शक्नुमः एतत् LAN केबल अस्ति अपि च एतत् LAN पोर्ट् अस्ति एतत् सङ्गणकं केनचन जालाकृतिना संयुक्तुं विद्यमानः तन्त्रसम्पर्कः वर्तते LAN केबल इत्यस्य अपरध्रुवं मोडेम अथवा Wi-Fi राउटर इत्यनेन समं योजितं वर्तते भवन्तः Wi-Fi सम्पर्काणां संरचनविषये पाठान्तरे ज्ञास्यन्ति LAN पोर्ट् यदा सक्रियं भवति तदा तत्रत्यं LED दीपः ज्वलति CPU इत्यत्र अन्यानि सीरियल पोर्ट् भवन्तः द्रष्टुं शक्नुवन्ति PDA इत्येतानि मोडेम अथवा अन्यानि सीरियल उपकरणानि संयोक्तुम् उपयुज्यन्ते CPU इत्यत्र कतिचन पैरेलल पोर्ट् अपि द्रष्टुं शक्नुमः प्रिंटर स्कैनर इत्यादीनि साधनानि अत्र युज्यन्ते अधुना ऑडियो जैक इत्येतत् पश्यामः माइक्रोफोन इत्यस्य संयोजनाय पिंक वर्णस्य पोर्ट् उपयुज्यते LAN in इत्यस्य अर्थात् रेडियो अथवा टेप प्लेयर इत्यस्य संयोजनाय नीलवर्णस्य पोर्ट् उपयुज्यते हेडफोन स्पीकर अथवा लाइन आउट इत्येतेषां संयोजनाय हरितवर्णस्य पोर्ट् उपयुज्यते अधुना वयम् अस्माकं सर्वान् अपि घटकान् योजितवन्तः स्मः इत्यतः सङ्गणकं चालयामः प्रथमतया मोनिटर अपि च CPU इत्यस्य पवर् सप्लाई पिञ्जौ नुदन्तु अधुना मोनिटर इत्यस्य उपरि विद्यमानं पवर् ऑन पिञ्जं नुदन्तु अनन्तरं CPU इत्यस्य अग्रतः विद्यमानं पवर् ऑन पिञ्जं नुदन्तु सामान्यतया सङ्गणकं यदा प्रथमवारं ऑन भवति तदा कृष्णपटलस्य उपरि पदानां किञ्चन स्ट्रिंग पश्यन्ति एतत् किञ्चन BIOS व्यवस्था अस्ति या च सङ्गणकस्य मुख्यसंसाधनाङ्गस्य विषये सूचनाः सङ्गणके कियती स्मृतिः अस्ति इत्यस्य सूचना अपि च हार्ड डिस्क ड्रैव् इत्येतेषां फ्लॉपी डिस्क ड्रैव् इत्येतेषां च विषये सूचनाः ददाति BIOS इत्येतत् सङ्गणकं यदा सक्रियं भवति तदा CPU इत्यस्मै तस्य प्राथमिकनिर्देशान् दातुं विद्यमानः तन्त्रांशः वर्तते ऑपरेटिंग सिस्टम् इत्येतत् सम्भरणस्य प्रक्रियां सङ्गणकस्य बूटिंग इति कथयन्ति आवश्यकाः सर्वाः अपि परीक्षाः यदा समाप्यन्ते तदा ऑपरेटिंग सिस्टम् इत्यस्य इंटरफेस भवन्तः पश्यन्ति यदि भवन्तः उबुन्तु लिनक्स इत्यस्य उपयोगं कुर्वन्तः सन्ति तर्हि पटलमिदं पश्यन्ति यदि भवन्तः विंडोज इत्यस्य उपयोगं कुर्वन्तः सन्ति तर्हि इदं पटलं पश्यन्ति अधुना वयं लैपटॉप पश्यामः एतानि सुबाह्याः सान्द्राः च भवन्ति एतत् लघु भवति अपि च उपयोक्तुः जाह्नुतः उपरि स्थापयितुं शक्यते अतः एतत् लैपटॉप इति कथ्यते एतस्मिन्नपि प्रायशः डेस्कटॉप सङ्गणके विद्यमानाः घटकाः एव वर्तन्ते एकं डिस्प्ले एकं कीलफलकम् इदं सूचितुम् अपि च नेविगेटिंग कर्तुम् उपयुज्यमानं टच पैड वर्तते CD DVD रीडर राइटर अपि च माइक तथा स्पीकर एतानि एकस्मिन्नेव घटके स्थापितं वर्तते अत्रापि LAN पोर्ट् अपि च USB पोर्ट्स् सन्ति अत्र किञ्चन वीडियो पोर्ट् अस्ति एतेन प्रोजेक्टर इत्यस्य संयोजनं लैपटॉप इत्यनेन समं कर्तुं शक्यते ऑडियो जैक इत्येतानि माइक तथा हेडफोन इत्यस्य चित्रकेन सुलभतया ज्ञातुं शक्यन्ते एतत् लैपटॉप इत्यस्मिन् विद्यमानम् अन्तस्थं व्यञ्जनं वर्तते यन्त्रस्य उष्णताम् एतत् निवारयति
AC एडाप्टर द्वारा लैपटॉप कृते विद्युच्छक्तेः प्रवाहः भवति अपि च अस्मिन् रीचार्ज कर्तुं योग्यं विद्युत्कोशम् अपि अस्ति अतः एतत् सुवाह्यम् अस्ति अपि च एतत् विद्युन्मूलात् दूरे स्थापयितुं शक्यम् संक्षेपेण अस्मिन् पाठे वयं डेस्कटॉप अपि लैपटॉप इत्येतेषां विविधघटकानां विषये डेस्कटॉप मध्ये विविधघटकानां योजनस्य विषये च ज्ञातवन्तः अधोनिर्दिष्टे लिंक मध्ये उपलभ्यमानं वीडियो पश्यन्तु इदं स्पोकन ट्युटोरियल प्रकल्पस्य सारांशं वदति यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिमम् उपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थम् अधो विद्यमाने अणुसङ्केते सम्पृच्यताम् contact@spoken-tutorial.org स्पोकन ट्युटोरियल प्रोजेक्ट टॉक टू अ टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था ICT MHRD भारतसर्वकारः इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थम् अधो विद्यमानं लिंक पश्यन्तु spoken-tutorial.org/nmeict-intro अस्मै पाठाय एनिमेशन अपि च 3D मॉडेलिंग इतीदं श्रीमती आरती कृतवती अस्ति पाठस्यास्य अनुवादकः IIT बाम्बे तः वासुदेवः प्रवाचकस्तु विद्वान् नवीन भट्टः उप्पिनपत्तनं धन्यवादाः